नमस्काराः सुहृदः सिद्धान्तकौमुद्याः द्वादिप्रकरणपाठे समेषां स्वागतम् अस्ति। अद्य पञ्चपञ्चाशदधिकशततमः पाठः प्रारभ्यते। विगते पाठे मारणतोषणनिशामनेषु ज्ञा इति धातुपर्यन्तं ग्रन्थे याः पंक्तयः ताः व्याख्याताः। ततः अग्रे अद्य कंपने चलिः इत्यारभ्य उपस्थितानां पंक्तीनां व्याख्यानं विधीयते। कंपने चलिः अर्थात कंपने अर्थे यह चल धातुः स घटादिगण पठितः सन मिद भवति मित्व कार्यं लभते मितां ह्रस्वः इति उपधा ह्रस्वो भवति। अयं धातुः अपूर्वः नास्ति अपितु अत्रैव भ्वादिगणे अग्रे ज्वलादौ पठिष्यते। लिखितमस्ति चल कंपने इति ज्वलादिः। अग्रे ज्वलादिगणः आयास्यति। ज्वलिति कसन्तेभ्यो णः इति णौ प्रत्यय विधानार्थं ज्वलादिगणे धातूनां पाठो वर्तते। तत्रैव ज्वलादिगणे अयं धातुः पठितः अस्ति चल कंपने इति। तस्यैव धातोः मित्वार्थम् अत्र अनुवादो वर्तते। कंपने अर्थे धातुः मित् भवति, अन्येषु अर्थेषु मित् न भवति। धातूनाम् अनेके अर्थाः भवन्ति। यद्यपि तत्रापि कंपने एव अर्थे पठितः, अत्रापि कंपने अर्थे एव पठितः। अत्र पाठेन कंपने अर्थे णौ मित्वं भवति, अन्येषु अर्थेषु मित्वं न भवति। मित्वे सति उपधा ह्रस्वो भवति तर्हि णौ चलयति इति रूपं भवति। मित्वाभावे ह्रस्वं न भवति तर्हि रूपं जायते चालयति इति। अतः अर्थभेदपुरस्सरम् उदाहरणं वक्ष्यति ग्रन्थकारः। चलयति शाखाम् इदम् उदाहरणम् अस्ति कंपने अर्थे। शाखां कंपयति इत्यस्मिन् अर्थे प्रयोगः वर्तते चलयति। वानरः शाखाम् आरुह्य तां शाखां कंपयति। कंपयति इत्यस्मिन् अर्थे चलयति इति प्रयोगो भवति। चल धातोर् णिचि हेतुमति च इति प्रेरणायां णौ परे धातोः उपधायाः आकारस्य वृद्धौ चालयि इत्यत्र घटादिगणे पाठेन घटादयो मितः इति गणसूत्रेण मित्वात् मितां ह्रस्वः इति उपधायाः आकारस्य ह्रस्वादेशो भवति। आकारस्य अकारः तेन चलि इति धातुर्भवति ण्यन्तः। तस्मात् धातोः लटिति पिशपि गुणे अयादेशे चलयति इति रूपम्। चलयति शाखां कंपने अर्थे अत्र मित्वात् उपधा ह्रस्वः अस्ति। कंपनात् अन्यत्र तु शीलं चालयति। घटादौ कंपने अर्थे पाठः वर्तते, अतः कंपने अर्थे एव मित्वं भवति। धातुस्तु अन्येषु अर्थेषु अपि भवितुम् अर्हति। यथा शीलं चालयति अत्र कंपन भिन्ने अर्थे प्रयोगः अस्ति। अत्र चालयति इत्यस्य अर्थः अस्ति अन्यथा करोति। भिन्न रूपेण विपरिणामयति। शीलं चालयति अन्यथा अन्येन प्रकारेण विपरिणमयति। कंपन भिन्नः अर्थः अत्र वर्तते, तस्मात् कारणात् अस्य मित्वं
नास्ति मित्वा भावात् उपधारस्वो न भवति। अतः चालयति इति प्रयोगः। चल धातोर हेतुमति च इति णौ नित्वात् उपधाया आकार से वृद्धौ आकारे चालयि चाली चाली इति धातोः लटिति पिशपि गुणे अयादेशे चालयति इति प्रयोगः। हरति इत्यर्थः इति स्वामी। शीलं चालयति इत्यत्र चालयति इत्यस्य हरति इत्यर्थः अस्ति इति व्याख्याकारः स्वामी वदति। एवमेव अन्यः अपि अर्थः भवितुम् अर्हति। णन्तस्य चालि धातोः यथा सूत्रं चालयति। अत्र चालयति इत्यस्य अर्थः वर्तते क्षिपति, क्षिपप्रेरणे क्षिपति, दूरं प्रक्षिपति। तर्हि एषु अर्थेषु कंपन भिन्नेषु अन्यथा करणे वा क्षेपणे वा मित्वा भावात् उपधारस्व न भवति। तर्हि प्रयोग द्वैविध्यं जातं। कंपने अर्थे हेतुमण्णौ चलयति इति प्रयोगः, कंपन भिन्ने अन्यथा करणे वा क्षेपणे वा चालयति इति प्रयोगः। तदर्थमेव अत्र घटादौ अस्य धातोः अनुवादः अस्ति। रूपाणि तु तानि एव भविष्यन्ति यानि अग्रे ज्वलादौ वक्ष्यन्ते चलकंपने धातोः। अतः तानि सर्वाणि रूपाणि तत्रैव वक्तव्यानि। अग्रे धातुरस्ति छदि रूर्जने। छदि ही ऊर्जने, ऊर्जने अर्थे छद धातु घटादौ मित्वार्थं पठितः। अयमपि अनूदितः एव, अनुवाद एव, न तु अपूर्वः। कुत्र पठितस्य अयम् अनुवादः इत्युच्यते छद अपवारणे इति यौजादिकस्य स्वार्थे निजभावे मित्वार्थोऽयम् अनुवादः। चुरादौ चुराद्यन्तरगणः युजादिगणः अस्ति। तस्मिन् युजादिगणे अयं धातुः पठितः अस्ति छद अपवारणे। तस्य चुराद्यन्तर्गत युजादिगण पठितस्य छद अपवारणे इत्यस्य अयम् अनुवादः अस्ति। चुरादौ यः छद धातुः सः मित् नास्ति। तर्हि तस्यैव यदि अयम् अनुवादः तर्हि अयं कथं मित् स्यात्? चुरादिगण पठितः छद धातुः मित् किमर्थं नास्ति? नान्ये मितो हेतौ इति निषेधात्। अहेतौ अर्थात स्वार्थिके णिचि ज्ञपादि पंचक व्यतिरिक्ताः ये धातवः ते मितो न भवन्ति। चुरादौ ज्ञपादयः पंचैव धातवः स्वार्थिके णिचि परतः मितो भवन्ति नान्ये। अन्येषु अयं छद अपवारणे धातुः अस्ति। ज्ञपादि पंचक भिन्नः अस्ति। अतः स्वार्थिके णिचि तु अयं मित् भवितुं नार्हति। अतः अस्य घटादौ पाठः किमर्थः इति प्रश्नः उपस्थितो भवति। तं प्रश्नं मनसि आधाय समाधानं वदति ग्रंथकारः। छद अपवारणे इति यौजादिकस्य स्वार्थे निज भावे मित्वार्थोऽयम् अनुवादः। एवं द्रष्टव्यं यत् चुरादौ यः युजादिगण पठितः छद अपवारणे इति धातुः तस्मात् धातोः स्वार्थिकः णिच् चुरादिभ्यो णिच् इति णिच् विकल्पेन भवति। आदृशाद् वा इति गणसूत्रेण किं भवति? णिज् विकल्पेन भवति।
तो स्वार्थिके णिचि न भवतु मित्वम परम निज भाव पक्षे हेतुमन णिचि हेतुमच्च इति सूत्रेण प्रेरणायां णिचि प्रत्यये तत्र मित्वार्थम तस्य धातोः अत्र अनुवादः कृतः। अत्र यह अनुवादः तेन किं भवति स्वार्थिक निज भाव पक्षे छद धातोः प्रेरणायां हेतुमति च इति सूत्रेण णिचि प्रत्यये परतः तत्र मित्वात् उपधायाः ह्रस्वो भवति। स्वार्थिके णिचि तो उपधा वृद्धौ छादयति इत्येव रूपं भवति परंतु हेतुमण्णौ उपधा वृद्धौ घटादि पाठे निमित्वात् मितां ह्रस्व इति ह्रस्वे छदयति इति प्रयोगो भवति। स्वार्थिक निजः विकल्पनात् तदेव उक्तम् छदिरूर्जने छद अपवारणे इति यौजादिकस्य चुराद्यन्तरगण पठितः यः युजादिगणः तदन्तर्गतः यः धातुः छद अपवारणे तस्मात् धातोः आदृशादवा इति गणसूत्रेण णिच् प्रत्ययः चुरादि प्रयुक्तः विकल्पेन भवति। अतः स्वार्थे निज भावे स्वार्थिको यो णिच् तस्य णिचः विकल्पनात् अभाव पक्षे मित्वार्थोऽयम् अनुवादः। कुत्र मित्वार्थः हेतुमण्णिचि हेतुमण्णौ प्रेरणायाम् अर्थे हेतुमति च इति सूत्रेण नौ प्रत्यये कृते तत्र मित्वार्थम् अत्र अस्य धातोः अनुवादः पठितो वर्तते। अतः अत्र पाठात् घटादयो मितः इति मित्वात् णौ उपधा वृद्धौ वृद्ध्या संपन्नस्य आकारस्य मितां ह्रस्व इत्यनेन ह्रस्वे अकारादेशे किं रूपं भवति छदयति इति। अनेकार्थत्वात् ऊर्जने अर्थे वृत्तिः। यदि प्रश्नः क्रियते चुरादिगणे यह धातुः छद अपवारणे तस्य यदा अपवारणम् अर्थः तदा मित्वम् ऊर्जने अर्थे कथं भवेत्। अत्र तु छदिरूर्जने इत्युक्तम् घटादि पाठेन किं भवति ऊर्जने अर्थे मित्वं भवति। चुरादिगण पठितस्य तु अर्थः अस्ति अपवारणम् तर्हि अपवारणार्थकस्य धातोः घटादि पाठेन ऊर्जने अर्थे कथं मित्वं भवितुम् अर्हति। अस्याः आशंकायाः समाधानम् उच्यते अनेकार्थत्वात्। धातवः अनेकार्थाः भवन्ति यद्यपि अपवारणम् अर्थः चुरादिगणे उक्तः तथापि अपवारणार्थकस्यापि छद धातोः क्वचित् अन्यः अपि अर्थो भवितुम् अर्हति। स अर्थः कः ऊर्जनम्। ऊर्जनम् इत्यस्य कः अर्थः ऊर्ज बल प्राणनयोः इति धातुः वर्तते तेन ज्ञायते यत् ऊर्जनम् इत्यस्य अर्थः अस्ति बलं बलवत्करणं किंच प्राणनम् प्राणधारणम्। निःश्वास प्रश्वासयोः निःश्वास प्रश्वासयोः या गतिः सा गतिः प्राणधारणम् इत्युच्यते। अनेकार्थत्वात् ऊर्जने अर्थे वृत्तिः धातोः वृत्तिः अस्ति धातोः अर्थः भवति ऊर्जनम्। छदन्तं प्रयुङ्क्ते छदयति उदाहरणम् अस्ति। छदन्तं प्रयुङ्क्ते प्रयुङ्क्ते प्रेरयति अस्मिन् अर्थे छद धातोः हेतुमति च इति प्रेरणायाम् अर्थे णौ प्रत्यये णित्वात् धातोः उपधायाः आकारस्य वृद्धौ छाद इति जाते घटादि पाठेन छदिरूर्जने इत्यनेन घटादयो मितः इति गणसूत्रेण मित्वात् मित्वफलं मितां ह्रस्वः इति उपधा ह्रस्वः आकारस्य आकारः। तर्हि छदि इति धातुरूपं जायते तस्मात् लटि
छदयति इति प्रयोगो भवति। अयं प्रयोगः कस्मिन् अर्थे भवति? ऊर्जने अर्थे। अतः छदयति इत्यस्य अर्थः कः भवति? बलवन्तं करोति अथवा प्राणवन्तं करोति। बलवन्तं करोति इत्यस्मिन् अर्थे, प्राणवन्तं करोति वा इत्यस्मिन् अर्थे मित्वात् उपधाहरस्वे छदयति इति रूपं जायते। अन्यत्र इमौ यौ अर्थौ उक्तौ किम्? ऊर्जनम्। ऊर्जनम् इत्यस्य अर्थः बलवत्करणं वा प्राण धारणं वा। आभ्याम अर्थाभ्याम यह भिन्नः अर्थः तस्मिन् अर्थे छादयति इत्येव प्रयोगो भवति। यथा अपवारणे अर्थे अपवारयन्तं प्रयुङ्क्ते इति छादयति। इदं द्रष्टव्यं विचारणीयं। स्वार्थिके णिचि अपि छादयति इति भवति। किंच अपवारणे अर्थे हेतुमण्णौ अपि छादयति इत्येव भवति। हेतुमण्णौ केवलम् ऊर्जने अर्थे मित्वं भवति, न तु अपवारणे अर्थे। अतः अपवारणे अर्थे यथा स्वार्थिके णिचि सति छादयति इत्येव भवति, तत्र तु मित्वं नास्त्येव। नान्ये मितो हेतौ इति निषेधात्। तथैव हेतुमण्णौ अपि अपवारणे अर्थे मित्वं न भवति। कस्मात्? मित्वं भवति ऊर्जने अर्थे। अपवारणे अर्थे मित्वाभावात् हेतुमण्णौ अपि छादयति इत्येव रूपम्। अवगतम्? अपवारणम् अर्थश्चेत् स्वार्थिके णिचि अपि छादयति, हेतुमण् णिचि अपि छादयति इत्येव। ऊर्जने अर्थे स्वार्थिके णिचि छादयति, हेतुमण् णिचि छदयति। अयं प्रयोग भेदः स्मरणीयः। अपवारयन्तं प्रयुङ्क्ते इत्यर्थः, छादयति इत्यस्य अर्थः। अत्र प्रेरणायां णिच वर्तते। स्वार्थे णिचि तु छादयति। यदा स्वार्थे चुरादिभ्यो णिच इति णिच भवति, यदा मित्वाभावात् छादयति इत्येव रूपं भवति, तस्य अर्थः भवति बली भवति। प्रेरणायां णिचि छादयति इत्यस्य अर्थः अस्ति बली करोति, बलवन्तं करोति। स्वार्थे णिचि प्रत्यये छादयति इत्यस्य अर्थो भवति बली भवति। अयम् अर्थभेदः। प्राणी भवति अपवारयति वा। त्रयोपि अर्थाः। ऊर्जने अर्थेपि स्वार्थिके णिचि छादयति इत्येव प्रयोगः। यदि ऊर्जनम् अर्थः अस्ति तर्हि छादयति इत्यस्य अर्थः कः? बली भवति, प्राणी भवति इति वा। यदि अपवारणम् अर्थः तर्हि छादयति इत्यस्य अर्थः अपवारयति इति। सम्यक्तया अवगतम्? यदि स्वार्थिकः णिच अस्ति तर्हि सर्वेषु अर्थेषु एक एव प्रयोगः, छादयति इत्येव। तत्र मित्वं नास्ति। यदि स्वार्थिक निज भाव पक्षे हेतुमण् णिच वर्तते तर्हि तत्र अर्थभेदात् प्रयोगभेदः। ऊर्जने अर्थे मित्वात् छदयति, अपवारणे अर्थे मित्वाभावात् छादयति। एवं प्रकारेण छदिरूर्जने इत्यस्य घटादिपठितस्य अनुदितस्य धातोः व्याख्यानं जातम्। रूपाणि तु लडादि लकारेषु तानि तानि सर्वाणि तत्रैव प्रकरणे चुरादौ वक्ष्यन्ते। अग्रे धातुरस्ति जिह्वोन्मथने लडि। लडि येषु प्रयोगेषु धात्वर्थ निर्देशे इक् प्रत्ययः वर्तते। इक् स्थितौ धातु निर्देशे। लडिः अर्थात लड धातु, छदिः अर्थात छद धातु, चलिः अर्थात चल धातु। प्रथमा विभक्त्यन्ताः एते प्रयोगाः सन्ति। प्रथमा विभक्तिरस्ति, सुप्रत्ययः अस्ति चलिः,
सो सकारस्य ऋत्वे विसर्गे रूपम अस्ति। चलिः अर्थात चल धातु। तत्र यह इक् प्रत्ययः सः कृत वर्तते। कृदन्तत्वात् चलि लडि अथवा छदि एतेषां प्रातिपदिक संज्ञा भवति। प्रातिपदिकत्वात् प्रथम एकवचने सौ एतानि रूपाणि भवन्ति। चल धातोः चलिः, छद धातोः छदिः, लड धातोः लडिः। एवं लडिः अर्थात लड धातुः जिह्वोन्मथने अर्थे मिद भवति घटादि पाठात्। अयमपि अनुदितः अस्ति धातुः, अनुवादः अस्ति, न तु अपूर्वः। कुत्र पठितस्य अयम् अनुवादः? उच्यते लड विलासे इति पठितस्य मित्वार्थोऽनुवादः। अस्य पाठः पूर्वम् आगतः लड विलासे, अत्रैव भुवादिगणे तत्र सर्वाणि रूपाणि उक्तानि, तस्यैव अयं मित्वार्थम् अनुवादः अस्ति। जिह्वोन्मथनम् अर्थश्चेत् किं भवति? मित् संज्ञा भवति, मित्वात् उभधा ह्रस्वो भवति, अन्येषु अर्थेषु न भवति। तर्हि उन्मथनम जिह्वोन्मथनम इत्यत्र समासः वर्तते। जिह्वायाः उन्मथनम जिह्वोन्मथनम। तो उन्मथनम इत्यस्य अर्थः कः? उच्यते उन्मथनम ज्ञापनम। उन्मथनम इत्यस्य अर्थः अस्ति अत्र ज्ञापनम। जिह्वा शब्देन षष्ठी तत्पुरुषः। जिह्वोन्मथने इति पदे जिह्वायाः उन्मथनम जिह्वोन्मथनम षष्ठी तत्पुरुषः समासः वर्तते। अतः जिह्वोन्मथनम इत्यस्य अर्थः जातः जिह्वा ज्ञापनम, जिह्वायाः ज्ञापनम। उदाहरणं वर्तते मित्वस्य लडयति जिह्वाम। जिह्वाम लडयति। लडयति इत्यस्य अर्थः रसान् ज्ञापयति। जिह्वाम रसनाम, लडयति रसान् ज्ञापयति। जिह्वायाः उन्मथनं ज्ञापनम् अर्थः वर्तते धातोः। अतः लडयति इत्यस्य अर्थः जातः जिह्वां ज्ञापयति। जिह्वां किं ज्ञापयति? तो जिह्वां रसान् ज्ञापयति। जिह्वा रसान् जानाति, अतां जिह्वां देवदत्तः रसान् ज्ञापयति इति लडयति जिह्वाम इति प्रयोगः। अत्र जिह्वोन्मथनम् अर्थः वर्तते। तस्मात् कारणात् धातोः मित्संज्ञा भवति। मित्वात् मितां ह्रस्वः इति उपधा ह्रस्वो भवति। तेन अणौ लडयति इति प्रयोगो जायते। तृतीया तत्पुरुषो वा जिह्वोन्मथनम् इत्यत्र समासान्तरम् अपि भवितुम् अर्हति। समासः कः? तृतीया तत्पुरुषः जिह्वया उन्मथनं जिह्वोन्मथनम्। अस्मिन् पक्षे उदाहरणं भविष्यति लडयति जिह्वया। जिह्वया लडयति अर्थः स एव ज्ञापयति। जिह्वया यद् उन्मथनं ज्ञापनं तत् जिह्वोन्मथनं। तस्मिन् अर्थे मित्वं भवति। उदाहरण भेदो जाता है। अस्मिन् पक्षे लडयति जिह्वया इति उदाहरणम्। जिह्वया रसं लडयति, ज्ञापयति, बोधयति। अन्ये तु जिह्वा शब्देन तद् व्यापारो लक्ष्यते समाहार द्वन्द्वोऽयम्। जिह्वोन्मथन शब्दस्य व्याख्यान्तरम् अपि विद्यते। केचिद् वदन्ति अत्र अर्थद्वयं वर्तते। जिह्वा इति एकः अर्थः, उन्मथनम् इति अपरः अर्थः। धातोः अर्थः जिह्वा इति तु न भवितुम् अर्हति। जिह्वा इति तु क्रिया नास्ति। तत्र उच्यते लक्षणया जिह्वा पदं जिह्वा व्यापारस्य अर्थस्य बोधकम्। जिह्वा अर्थात् जिह्वा व्यापारः, व्यापारः क्रिया। तो एकः अर्थः जिह्वा व्यापारः, अपरः अर्थः उन्मथनम्। एवं च अर्थद्वयम्। यदि अर्थद्वयम् तर्हि तु द्विवचन विभक्तिः स्यात्, जिह्वोन्मथनयोः एवं प्रयोगः स्यात्। परन्तु अत्र एकवचनम् अस्ति, तर्हि द्वौ अर्थौ कथम् अत्र वर्तेते? तत्र उच्यते समाहार द्वन्द्वोऽयम्। जिह्वा च
उन्मथनं च तयोः समाहारः इति जिह्वोन्मथनं तत्र जिह्वोन्मथने एवं च अर्थद्वयम् अत्र करणीयम् जिह्वा अर्थात जिह्वा व्यापारः तस्मिन् अर्थे उदाहरणम् अस्ति लडयति शत्रुं शत्रुं लडयति जिह्वा व्यापारेण गर्हयति निन्दति युद्धक्षेत्रे यदा सम्मुखौ भवन्तः सम्मुखाः भवन्तः शत्रवः तदा परस्परं गर्हयन्ति लडयति इत्यस्य जिह्वा व्यापारेण गर्हयति इत्यर्थः इदम् उदाहरणम् अस्ति जिह्वा व्यापार पक्षे उन्मथन पक्षे लडयति दधि उन्मथनं नाम अत्र विलोडनम् मातरः दधि विलोडनेन नवनीतं रचयन्ति अत्र लडयति इत्यस्य विलोडनम् अर्थः भवति अतः दधि लडयति अर्थात दधि विलोडयति दधनां विलोडनेन नवनीतं जनयन्ति इत्यर्थः एतयोः द्वयोः अर्थयोः मित्वं भवति जिह्योन्मथनात् अन्यस्मिन् अर्थे मित्वं न भवति मित्वाभावस्य उदाहरणम् अस्ति अन्यत्र अर्थात जिह्वोन्मथन भिन्ने अर्थे लाडयति पुत्रं पुत्रं लाडयति हिंदी भाषायां लाड़ भवति लाड़ करता है बच्चों को लाड़ प्यार करता है लाडयति अर्थात लालयति लालयति इति प्रयोगोपि भवति लालयेत् पंचवर्षाणि 10 वर्षाणि ताडयेत् प्राप्ते तु षोडशे वर्षे पुत्रं मित्रवदाचरेत् 5 वर्ष पर्यन्तं बालानां लालनं कर्तव्यम् इति प्रथा वर्तते अत्र जिह्योन्मथनात् भिन्नः अर्थः लाडन रूपः लालन रूपः अर्थः वर्तते अतः अत्र मित्वं न भवति मित्वाभावात् उपधारस्वाभावे लाडयति इति प्रयोगो भवति लाडयति पुत्रम् इति एवं च अर्थभेदात् प्रयोगभेदाः उक्ताः अत्रैव पाठविरामो भवतु। ओम शांति शांति शांति।